अपीतकुचाम्बस्तवः आनन्दसिन्धुलहरीमृतांशुमौले रासे विनामृतनिर्मितभर्तिमच्नोः आनन्दवल्लिविततेरमृतार्द्रगुच्छम् अम्ब स्मराम्यहम पीतकुचेव पुस्ते निर्निद्रकोकनदकोमलकान्तमम्ब नित्यं सुधानिकरवर्षिपदं त्वदीयं मूर्धाकरज्वररुजा मम तापितस्य मूर्धीक्षणं सकृदपीतकुचे निदेहि शीतांशुकोटिसुषुमासि शिरैः कटाक्षैः अव्याजभूतकरुणारसपूरपूर्णैः कर्पूरधूलिमिव दिक्षु समाकिरद्दिः अम्बक्षणं स्रपय मामरुणाग्रिमान्ये आविर्भवक्षणमपि तकुचे पुरस्तात् अम्बज्वरेण महता मम तापितस्य येन तदङ्गिरुचिजालसुधाप्रवाहे मग्रस्तदैव तनुतापममुं त्यजेयं नानाविधैर्नलिनजातलिपिप्रक्लम्पैः आनीतमूर्छमधिकं चुबितैर्ज्वराद्यैः आश्वासय क्षणमपीतकुचे कराग्र क्रीडाकनत्कणकहल्लकसौरभेन कण्ठे विषमुचे भुजगा कपर्दे पार्श्वे च भूतपतयः प्रमताश्च भीमाः शोणाचलेशमुपसृत्य भजेत को वा न स्यात्तवाम्बसविधे यदि सन्निधानं शक्तिर्जगज्जननपालनभञ्जनेषु भोगेषु दिव्यमहिषी तरुणेन्दुमौलेः सिद्धिः करप्रणयिनी तव सन्निधानं यन्नासि तस्य तदपीतकुचे न जाने त्वं साक्षिणी प्रलयभैरव ताण्डवानां त्वं शेषिनी सहरिदातृचराचराणां त्वं मोचिनी सकलसंस्मृतिजालकानां त्वं ब्रह्मसंविदमपीतकुचे नमामि। श्री अप्पय्यदीक्षितैन्द्रैः कृतः अपीतकुचाम्बस्तवः सम्पूर्णः।